उपरि द्वितीयायां तिथौ बुधवासरे धनिष्ठा नक्षत्रे सुयोगे सुकरणे शुभ पुण्य तिथौ। आपका नाम रखने, गोत्र। मम कायिक वाचिक मानसिक ज्ञात अज्ञात सर्वपाप शमन पूर्वकम आयु आरोग्य ऐश्वर्यादि वृद्धि हेतुवर्थक सकल मनोकामना सिद्ध्यर्थम हेतवे एतत् समये स्वकीय आवासे कृतस्य अनेकानेक नाम्नः गोत्राय ब्राह्मणाय द्वारा श्री गोस्वामी तुलसीदास विरचित श्री रामचरितमानस अंतर्गत सुंदर सोपान पाठ मंगल भवन अमंगलहारे द्रटो दशरथ अजिर बिहारी इति संपुटित मंत्रेण सुंदर सोपान पाठ संकल्प अहं करिष्ये। तत्र पूर्वे श्रीराम रामाय सपरिवाराय सपरिवाराय पूजनं यथापलब्धि सामग्री द्वारा पूजन संकल्प अहं करिष्ये। ओम जागतो नमोदय सुदेव ज्योतिषां विवेकं तन्मे संकल्पमस्तु। ओम शुभं भव, करोतु कल्याणम्, आरोग्यं संपदां शत्रुबुद्धि विनाशाय दीपज्योते नमस्तुते। दीपस्य देवताभ्यो नमः। प्रार्थना पूर्वक नमस्कार करोमि। ॐ हरि ओम गजाननं भूतगणादिसेवितं कपितजम्बूफलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। ॐ अम्बे अम्बिके अम्बालिके नमानयति कश्चन सुरतस्वकस्वन्द्रिकां कां प्रियवासनिग्मन्। ॐ श्री गणेशाम्बिकाभ्यां नमः। ध्यानार्थे तां पुष्पाणि समर्पयामि। ॐ मानस्तोके तने मानायुष्मान गोसमान वस्वे सूर्यरेखा मानव भानु सर्वित्वा हवामहे। ॐ श्री वामदेवराय नमः। ध्यानार्थे तां पुष्पाणि समर्पयामि। श्री वामदेवराय नमः। ॐ ब्रह्मा मुरारी त्रिपुरान्तकारि भानु सदैव सुतोदश पुरुष शुक्र शनि राहु केतवः सर्वे ग्रहाः शान्तिग्रहाः भवन्तु। ॐ श्री सूर्याय नमः नमः। ध्यानार्थे तां पुष्पाणि समर्पयामि। अच्छा लेके तीनों जगह। ॐ मनोजदेवरामाजस्य वृष्णिगुणतनोत्वष्टं जगुसमुदाय विश्वनिवास हिमाचल धाम। ओम प्रतिष्ठा प्रतिष्ठा प्रतिष्ठा। अच्छा, फूल के राम जी के परिवार के। ओम रक्तांबो।